अहे बुद्धिजमन्त्रं मे गोपाज यमृषयस्त्रैविदा विदुः ऋचः सामा नियजोगुंषि सायिश्रीरमृता सताम्। वागीषाद्यासु मनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्या स्युः तं नमामि गजाननम्। श्रीगुरुभ्यो नमः। केन्द्रीय संस्कृत विश्वविद्यालयस्य श्री राजीव गांधी परिसरस्थ भारतीय दर्शनानुसंधान केंद्र द्वारा दर्शनेषु प्रत्यक्ष प्रमाण विमर्शः इति विषयिणी दिनत्रयव्यापिनी विद्वद्गोष्ठी समनुष्ठीयमाना वर्तते। तस्याः विद्वद्गोष्ठ्याः प्रथमदिनस्य चतुर्थसत्रे वयं स्मः। तत्र सत्रस्यास्य अध्यक्षत्वेन सम्प्रार्थिताः आचार्याः मीमांसा विद्याशाखायाः अध्यक्षाः आचार्याः सुब्राजवी भट्टवर्याः तानहं सम्प्रार्थये वेदिकाम् आगत्य स्थानम् अलङ्कुर्वन्तु इति। एवमेव सत्रेऽस्मिन् पत्रप्रस्तोत्रत्वेन समागताः वर्तन्ते आचार्याः सूर्यनारायणभट्टमहाभागाः। तानपि अहं सम्प्रार्थये वेदिकाम् अलङ्कुर्वन्तु इति। एवं सत्रेऽस्मिन् निरञ्जनभट्टमहोदयः पत्रप्रस्तोत्रत्वेन समागतः वेदिकाम् आगत्य स्थानम् अलङ्कुर्वन्तु इति तानहं सम्प्रार्थये। अध्यक्षाणाम् अनुमत्या सभेयम् अग्रे सञ्चाल्यते। आगते तत्र सत्रेऽस्मिन् अस्माकं प्रार्थनाम् अङ्गीकृत्य अध्यक्षपदम् अलङ्कुर्वन्ति मीमांसा विद्याशाखायाः ज्येष्ठाः आचार्याः सुब्राजभी भट्टमहाभागाः। तेभ्यः संगोष्ठीपक्षतः सर्वेषां पक्षतश्च हार्दं स्वागतं व्याहरामि। एवं मीमांसा विद्याशाखायाः समन्वयकाः आचार्याः सूर्यनारायणभट्टमहाभागाः तेभ्यः अपि सन्दर्भेऽस्मिन् हार्दं स्वागतं व्याहरामि। एवं वेदान्तविद्याशाखीयः शोधच्छात्रः निरञ्जनभट्टमहोदयः तेभ्यः अपि अहं सन्दर्भेऽस्मिन् स्वागतं व्याहरामि। एवं उपस्थितेभ्यः सर्वेभ्यः प्राध्यापकेभ्यः छात्रेभ्यश्च स्वागतं व्याहरामि। इदानीम् आचार्याः सूर्यनारायणभट्टमहाभागाः स्वविषयप्रस्तुत्य अस्मान् उद्बोधयन्ति। तानहं सम्प्रार्थये स्वविषयम् उद्बोधयन्तु इति। एतेषाम् आचार्याणां विषयः प्रत्यक्षसूत्रार्थविचारः इति मीमांसाविषयिणी इयं प्रस्तुतिः। तानहं सम्प्रार्थये अस्मान् उद्बोधयन्तु इति। श्रीगुरुभ्यो नमः। विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयःप्राप्तिनिमित्ताय नमः सोमार्धधारिणे। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सत्रस्यास्य अध्यक्षं वहन्तः पूज्याः आचार्याः अन्ये च प्राध्यापकाः दर्शन विद्याशाखीयाः छात्राः। वास्तवम् इदं सत्रं नाम मीमांसाशास्त्रे किञ्चित् पारिभाषिकं पदं भवति। अदक्षिणाको हि यज्ञः। एवं सत्रे ये यजमानाः ते एव ऋत्विजः। इदमपि सत्रं प्रायः सर्वेपि परिसरीयाः एव सन्ति। सर्वेपि
गृहस्थानीयाः एव सन्ति, तस्मात् अस्य सत्रमिति नाम अन्वर्थं भवति। दक्षिणां नगरं च इतोपि सत्रस्य विशेषणम् अत्र युज्यते च। सर्वे फलभागिनः अपि भवन्ति, दक्षिणा नास्ति। ज्ञानसत्रमिति कृत्वा ज्ञानफलभागिनः सर्वे भवन्ति खलु। सर्वेषु दर्शनेषु शास्त्रेषु वा प्रतिपाद्यः विषयः कश्चन मुख्यः भवति, अन्ये च अवान्तरविषयाः बहवः भवन्ति। प्रतिशास्त्रं केचन विषयाः समानाः अपि भवन्ति, केचन विषयाः स्वशास्त्रानुसारेण भिन्नाः अपि भवन्ति। शास्त्रान्तरे प्रतिपादितः विषयः अन्येन शास्त्रेण न स्वीक्रियते इति वक्तुं न शक्यते। यदि स च विषयः स्वशास्त्रेण सह अविरुद्धः स्यात् तर्हि सः गृह्यते, तथैव गृह्यते। कदाचित् यदि विरुद्धः स्यात् तदानीं स्वकीयसिद्धान्तरीत्या सः विषयः प्रतिपाद्यते। अत एव भट्टपादैः उच्यते श्लोकवार्तिके, मीमांसाख्यातु विद्येयं बहुविद्यान्तराश्रिता इति। यतोहि इदं मीमांसाशास्त्रं वेदवाक्यार्थ तात्पर्यनिर्णयार्थं प्रवृत्तं। न केवलं तात्पर्यनिर्णयः अत्र क्रियते, यादृशः वेदार्थः यागादिरूपः अत्र निर्णितः तादृशस्य अनुष्ठानमपि क्रियते इति कृत्वा इदं शास्त्रम् अत्यन्तं प्रायोगिकं शास्त्रम्। अतः शास्त्रान्तरेषु प्रतिपादिताः विषयाः ये च अविरुद्धाः ते अत्र स्वीकृताः सन्ति। तादृशः कश्चन अयं विषयः भवति यः अस्माभिः दर्शनेषु प्रत्यक्षप्रमाणविमर्शः इति, प्रत्यक्षम् इति यत् प्रमाणं तत् प्रमाणं शास्त्रान्तरेषु अपि प्रतिपादितम्, अस्मिन्नपि शास्त्रे इदं प्रमाणं प्रतिपादितम्। इदं प्रमाणं किमर्थं शास्त्रेऽस्मिन् स्वीकृतम् इति किञ्चित् चिन्तनीयम्। वाक्यशास्त्रमिति शास्त्रमिदं प्रसिद्धं, प्रमाणशास्त्रमिति न्यायशास्त्रं प्रसिद्धं। तर्हि प्रमाणशास्त्रमिति प्रसिद्धं यन्न्यायशास्त्रं तत्र प्रतिपादितं यत् प्रत्यक्षाख्यं प्रमाणं, तादृशस्य प्रमाणस्य निरूपणं शास्त्रेऽस्मिन् किमर्थं क्रियते इति अत्रैव सन्देहमुत्पाद्य इदं शास्त्रं न प्रत्यक्षनिरूपणार्थम् अथवा यदा धर्मविचारः धर्मजिज्ञासा आरभ्यते शास्त्रेऽस्मिन्, अनन्तरं तस्य धर्मस्य लक्षणं प्रमाणञ्च प्रोक्तं, प्रथमसूत्रेण शास्त्रमिदम् आरम्भणीयमिति प्रतिज्ञातं, शास्त्रस्यास्य विषयः वेदार्थ रूपः धर्मः इति, स च चोदनैकगम्यः इत्यपि चोदनालक्षणार्थो धर्मः इति सूत्रेण प्रतिपादितं। पश्चाच्च तस्य निमित्तपरिष्टिः इति परीक्षापि कृता। अनन्तरं तादृशः धर्मः यश्च चोदनैकगम्यः सः प्रत्यक्षादिना किमर्थं प्रत्यक्षादीनामपि प्रमाणानां प्रसिद्धत्वात् तेषां तैः प्रत्यक्षादिभिः अयं कुतः न गम्यः धर्मः इति जिज्ञासामुत्पाद्य इत्याक्षेपम् उद्भाव्य इदं सूत्रं प्रवृत्तं। सत्संप्रयोगे पुरुषस्येन्द्रियाणां बुद्धिजन्म तत्प्रत्यक्षम् अनिमित्तं
विद्यमानोपलम्भनत्वादिति। सत्संप्रयोगे पुरुषस्येन्द्रियाणां बुद्धिजन्म तत्प्रत्यक्षम् इति सूत्रस्य यः एकदेशः इदं सूत्रं न प्रत्यक्ष लक्षणनिरूपणपरं यदि प्रत्यक्ष लक्षणं निरूपयितुम् इदं सूत्रं प्रवृत्तं स्यात् यदि तर्हि अनुमानादीनामपि लक्षणं भगवता सूत्रकारेण कृतं स्यात्। केवलं प्रत्यक्षसूत्रमेव कण्ठतः सूत्रकारेण प्रोक्तमस्ति, अनुमानादीनि सूत्रकारेण कुत्रापि न प्रदर्शितानि। तानि शब्दानि ते शब्दाश्च तत्र तत्र दृश्यन्ते, परन्तु यथा प्रत्यक्षप्रमाणसूत्रं भगवता सूत्रकारेण प्रणीतं तथा इतराणि प्रमाणानि तथा कण्ठतः नोक्तानि। यदि एवं तदानीं वैलक्षण्यं न स्यात्, परन्तु अत्र प्रमाणानि प्रोक्तानि सन्ति। शास्त्रेऽस्मिन्नपि प्रमाणानि प्रोक्तानि यानि असाधारणप्रमाणानि इति कथ्यन्ते। शास्त्रान्तरेषु यानि न प्रतिपादितानि तानि असाधारणप्रमाणानि शास्त्रेऽस्मिन् प्रतिपादितानि इति कृत्वा अत्रापि प्रमाणानि सन्ति, परन्तु शास्त्रान्तरेषु अप्रतिपादितानि प्रमाणानि अत्र निरूपितानि सन्ति। अतः प्रमाणशास्त्रमिति शास्त्रान्तरस्य अस्य च वैलक्षण्यं न स्यात्। अतः इदं वाक्यशास्त्रमित्येव तत्र प्रसिद्धं प्राप्नोति। वाक्यशास्त्रं नाम वेदवाक्यानां तात्पर्यार्थनिर्णयः शास्त्रेऽस्मिन् कृतः इति। अतः इदं सूत्रं न प्रत्यक्षप्रमाणस्य लक्षणं निरूपयितुं प्रवृत्तं, किन्तु इदं प्रत्यक्षं धर्मे प्रमाणं भवितुं नार्हति इति धर्मस्य प्रतिपादकम् इदं प्रमाणं भवितुं नार्हति इति द्योतयितुम् इति दर्शयितुम् इदं सूत्रं प्रवृत्तम् इति वार्तेकारैः आदावेव इदम् उक्तम्। धर्मः इत्यनेन इदानीं किं विवक्षितम्? तत्र पूर्वस्मिन् सूत्रे धर्मः इत्यनेन चोदनाप्रतिपाद्यः अर्थः यागादिः। तर्हि तत्र इदं किमर्थं न भवति? किं प्रत्यक्षं वा? उच्यते विद्यमानोपलम्भनत्वादित्यनेन कथं भवितुमर्हति शङ्का कथम् उत्पन्ना? धर्मे प्रत्यक्षं प्रमाणम् इति शङ्का कथम् उत्पन्ना? न, इदानीं धर्मे इदं प्रमाणं भवितुं नार्हति इत्युक्तं खलु, लक्षणपरं नास्ति सूत्रं। तर्हि सूत्रस्य प्रयोजनं किम्? तत्रैव खलु इदमुक्तम्। इदानीं यागादिरेव धर्मः इत्युच्यते चेत् तत्र किमर्थं प्रत्यक्षं प्रमाणं भवितुं नार्हति इति प्रश्नः। तत्र एवमस्ति। स एव प्रश्नः। अवगतं। न यागः नाम कथं प्रमाणं भवति वा? यागः इत्यनेन किम् उच्यते? श्रेयस्साधनताको हि यागः। तत्र न तथा त्यागात्मकः यागः त्यागरूपः इति यदि उच्यते सोऽपि प्रत्यक्षमेव भवति। यागस्वरूपं तु तत्, किन्तु यागस्य यागत्वेन रूपेण न धर्मत्वं। न यागः श्रेयस्साधनताको हि यागः इति उच्यते। तत्र धूमः दृश्यते, यागः दृश्यते, तस्मात् धर्मः प्रत्यक्षीभूतः इति स्यात् खलु शङ्का। यागः प्रत्यक्षः। इदानीं यागपदार्थो यः विवक्षितः अथवा यः प्रतिपिपादयिषितः सः प्रत्यक्षविषयो न वा इत्येव। किन्तु यागस्य स्वरूपद्वयमस्ति। यागत्वम् एकः धर्मः, श्रेयस्साधनत्वम् अपरः धर्मः। श्रेयस्साधनताको हि तेषां नित्यं वेदात् प्रतीयते इति उच्यते। यागत्वेन रूपेण प्रत्यक्षत्वम् अस्ति, किन्तु तत्त्वेन धर्मत्वं नाङ्गीक्रियते। तदुक्तं भट्टपादैः श्रेयस्साधनताह्येषां नित्यं वेदात् प्रतीयते। श्रेयस्साधनताह्येषां नित्यं वेदात् प्रतीयते ताद्रूप्येण च धर्मत्वं तस्मान्नेन्द्रियगोचरः। भवतां प्रश्नस्य इदमुत्तरं। तस्मान्नेन्द्रियगोचरः साधनत्वं तु न प्रतीयते। न प्रत्यक्षादिगम्यं। शास्त्रादेव अवगन्तव्यं तत्। प्रत्यक्षादिगम्यं न श्रेयस्साधनत्वं, तत्तु वेदमात्रगम्यम्। धर्मत्वेन रूपेण तु न गृह्यते। तत्र पूर्वपक्षस्य अयम् आशयः प्रत्यक्षमपि प्रसिद्धं प्रमाणं खलु। एवं प्रसिद्धत्वादेव प्रत्यक्षं धर्मे प्रमाणं भवतु। सत्यं। कुतः प्रत्यक्षं प्रमाणं भवितुं नार्हति? प्रत्यक्षं विद्यमानस्यैव पदार्थस्य भवति। धर्मस्तु इदानीं वर्तमाने नास्ति खलु धर्मः, अनुष्ठानानन्तरं सः जायते। भविष्यत्कालिकः इति
न अनुष्ठानानन्तरं साधनत्वं जायते एवम् अदृष्टरूपमिति न अदृष्टरूपमिति तु नोच्यते खलु अपूर्वशब्देन यदुच्यते इदानीं सः धर्मपदार्थो नास्ति पूर्वं न गृह्यते हा, श्रेयस्साधनताकत्वं विशिष्टयागादिः धर्मः सत्यं तादृशसाधनत्वांशे प्रत्यक्षविषयत्वं नास्ति तत्र तस्य कालान्तरभावित्वात् एवं यागः साधनत्वांशेऽपि प्रत्यक्षं स्यात् किन्तु अत्र न भवति तदेव यागः इति किल? स्वर्गसाधनम् इत्ययम् अंशः न प्रत्यक्षगम्यः। साधनत्वं तु प्रत्यक्षतः न गृह्यते कारणत्वं प्रत्यक्षतः गृह्यते अन्वयव्यतिरेकाभ्यां यत्र अन्वयव्यतिरेकाभ्याम् इति कथ्यते तर्हि न प्रत्यक्षत्वं। न कारणत्वं न गृह्यते इति वा अन्वयव्यतिरेकौ प्रत्यक्षौ भवतः कारणत्वम् अतीन्द्रियमिति वा अन्वयव्यतिरेकाभ्यां कल्प्यते खलु। कारणत्वं कारणस्वरूपमिति यदा स्वीक्रियते तदानीं तु प्रत्यक्षमेव वक्तुं शक्यते खलु कारणत्वं नाम किम् इति चेत् कार्यनिहितपूर्ववर्तित्वं कार्यं इदानीं द्वयमपि स्वीकुर्मः कारणत्वं कारणस्वरूपम् इति पक्षेपि प्रत्यक्षत्वं तस्य उपपादयितुं शक्यते कारणत्वम् इति अतिरिक्तः पदार्थः इति पक्षेपि वक्तुं शक्यते किन्तु प्रत्यक्षत्वम् अङ्गीक्रियते वा? स्वरूपात्मकपदार्थानां यत् स्वरूपत्वं तस्य प्रत्यक्षत्वे एतस्यापि प्रत्यक्षत्वम् इति नियमः वक्तुं शक्यते न कुत्र व्यभिचारः अस्ति यत्र यत्र तस्य अधिकरणं प्रत्यक्षं तत्र तु अवश्यम् अस्यापि प्रत्यक्षं वक्तुं शक्यते यत्र अधिकरणं न प्रत्यक्षं तत्र अस्य प्रत्यक्षत्वं नास्ति नाम कारणत्वादिपदार्थस्य एवं सत्यं प्रतियोगित्वं प्रत्यक्षम् इति तु न भवति प्रतियोगित्वम् इति अतिरिक्तः पदार्थो वा प्रतियोगिस्वरूपं वा इति अन्यः विषयः सः अस्ति महान् तत्र अन्यत्र विचारः एवं सत्यं तदेव अतः तत्र फलम् अपि कारणत्वादिकम् अतीन्द्रियमिति तु कुत्रापि न श्रुतं तथा तु कुत्रापि निरूपणं मया तु न स्मर्यते तावत्। अन्वयव्यतिरेकाभ्यां गम्यते इति तत्र कारणत्वं गम्यते इति व्यवहारः अस्ति अन्वयव्यतिरेकाभ्यां गम्यते इति च अतीन्द्रियमिति नार्थः अनुमानेन गम्यते न तथा नास्ति गम्यते। तथा नास्ति यथा इदानीम् अभावप्रत्यक्षं भवति खलु किन्तु श्रेयः पदार्थः वेदेन अत्र तु इदानीम् तत् न गृह्यते इत्यत्र तु संशयो नास्ति सामान्यतया यद् पृष्टं तत्र उक्तं अत्र कारणत्वम् तु अतीन्द्रियमिति कुत्रापि नोक्तं तथा नास्ति। इदानीं यागस्य कारणत्वम् अङ्गीक्रियते वा न वा? तद्विषये चिन्ता नास्ति कारणत्वम् अतीन्द्रियम् इत्यपि अस्माकं हम्म। इदानीम् एतैः उच्यमानं यदस्ति खलु तत् प्रतिपादनीयं तत्र तु सम्यक् तत् प्रतिपन्नमेव तत्र तु विप्रतिपत्तिः नास्ति तद् अवगतमेव एवं नोच्यते मया सामान्यतः कारणत्वम् अतीन्द्रियं न भवति इति सामान्यतः इति नैव भवति यत्र प्रतियोगी अनियोगी वा एवं कारणसम्बन्धी फलं यादृशं भवति सत्यं कारणत्वस्य अतीन्द्रियत्वं कारणस्य वा अतीन्द्रियत्वं तदा कारणत्वस्य अतीन्द्रियत्वम् एवं इति रीत्या विशिष्य व्यवस्था वक्तव्या तदेव उक्तं मया अत एव उक्तम् आश्रयः कारणत्वस्य आश्रयः यादृशः तदनुरोधेन अस्माभिः चिन्तनीयम् इन्द्रिययोग्यं वा अतीन्द्रियं वा इति सामान्यतया कारणत्वं तत्र यागादि फलम् एवं सत्यं तत्र यागः यागादीनां नाम इच्छारूपत्वात् इच्छा मास्तु इदानीं दृश्यमान यदि यत्किञ्चित् वर्तते व्यापारः तत् सर्वोऽपि तु दृश्यः इदानीं सपदार्थस्तु न अतीन्द्रियः तत्र फलम् अतीन्द्रियं श्रेयः तस्य अतीन्द्रियत्वात् तत् साधनता अतीन्द्रिया एवं तत्र संशयः नास्ति किम् अन्वयव्यतिरेकौ एव अतीन्द्रियम् अत्र तु भवति एवं सत्यं तत्र अन्वयव्यतिरेकयोः प्रत्यक्षत्वम् अस्ति एवं परन्तु अन्वयव्यतिरेकग्राह्य कारणत्वस्य प्रत्यक्षत्वं वा अन्वयत्वं वा इति विषयः पृथक् चिन्तनीयः इति भाति तद्विषये तु तथा अतीन्द्रियत्वम् इति कुत्रापि मया तु न श्रुतं उपपन्नं प्रकृते तु विप्रतिपत्तिः नास्ति अन्वयव्यतिरेको यत्र गृह्येते तत्र कारणत्वमपि अतीन्द्रियमिति तेषाम् आशयः नैव यत्र अन्वयव्यतिरेकौ गृह्येते तत्र अन्वयव्यतिरेकाभ्यां कारणत्वम् अङ्गीक्रियते निर्णीयते न शक्यते इति
अनुमीयते इत्यर्थः। तदानीम् अनुमानम् अपि अन्वयव्यतिरेकाभ्यां कारणत्वम् अनुमीयते इति वक्तव्यं। न सर्वत्र अत्र तु भवति, अत्र मास्तु, सामान्यतः लोके सामान्यतया कारणत्वम् अनुमीयते इति नास्ति। अन्वयव्यतिरेकाभ्याम् इति कथ्यते खलु। अन्वयव्यतिरेकाभ्यां सिद्ध्यति अयं कार्यकारणभावः, तच्च कारणत्वम् अतीन्द्रियमिति नोच्यते। प्रत्यक्षम् इत्यपि उच्यते वा? प्रत्यक्षमेव। तत् कथम् अति कारणत्वं प्रत्यक्षम् इति अस्ति वा? यत्र सम्भवति तत्र तु भवति, अत्र तु न भवति। प्रत्यक्षं यत्र कदाचित् प्रत्यक्षत्वं कदाचित् अनुमेयत्वम्। अतएव नित्यं शास्त्रादेव आगन्ते। एवं सर्वं तस्य सत्यं, तदानीं तु प्रत्यक्षम् इत्येव। दण्डघटस्थले अन्वयव्यतिरेकाभ्याम् इति नाङ्गीक्रियते खलु प्रत्यक्षत्वात्। न तत्रापि नियतत्वम् अङ्गीक्रियते तावदेव। कारणत्वं तु प्रत्यक्षं। नियतत्वम् एव कारणत्वं। कारणत्व शरीरे प्रविष्टं तदपि नियतत्वं तावदेव। विशेष्यं चेत् तदपि कारणत्वं, एवं। विशेषणं चेत् वृत्तित्वं कारणत्वम्। अतः यश्च यागादिः प्रत्यक्षाद्यगोचरः, यागादेः करणत्वं तु केवलं शास्त्रादेव अवगन्तव्यम्। अतएव खलु यागः यः अनुष्ठीयते आदौ तु अनुष्ठानं न भवति खलु। अतः प्रत्यक्षं विद्यमानस्य पदार्थस्य सन्निकर्षे सत्येव भवति। यागस्तु अलौकिकः, अलौकिकपदार्थः अलौकिकेनैव प्रमाणेन गम्यः। प्रत्यक्षादीनां तु लौकिकत्वम्। अतएव शास्त्रेऽस्मिन् पुरुषान्तरं यागादिकं कुर्वाणं दृष्ट्वा अयम् एवं कृत्वा स्वर्गं यास्यति इति रीत्या कारणत्वम् अवधार्यापि प्रवर्तते। परन्तु तदपि शास्त्रादेव अवगन्तव्यं खलु। शास्त्रस्य अपेक्षा नास्ति। एकं कञ्चन पुरुषं दृष्ट्वा पुरुषान्तरं प्रवर्तते, तं दृष्ट्वा पुरुषान्तरं प्रवर्तते, तं दृष्ट्वा च पुरुषान्तरं तत्तु सत्यनारायणकथादिषु दृश्यते खलु। तं व्रतमनुतिष्ठं पुरुषं दृष्ट्वा तेन एतादृशं फलं जातमिति। तत्र अत्र शास्त्रस्य नैव तत्र प्रवृत्ति अतिशयः जायते इति वक्तव्यं। तथापि प्रत्यक्षता तु नास्ति। प्रवृत्तिशैघ्र्यम् इति वा प्रवृत्ति अतिशयः इति वा वक्तव्यं। प्रवृत्तिस्तु विधिनैव। प्रत्यक्षता तु नास्ति खलु। प्रवृत्तिस्तु विधिनैव। प्रत्यक्षं तत्रैव यत्र अन्वयव्यतिरेके प्रत्यक्षं तु न भवति। प्रत्यक्षं न भवति। किं फलस्य फलस्य तु प्रत्यक्षता नास्ति। प्रवृत्तिरपि तथैव। अतएव तत्र ज्ञात्वा अतिशयः यस्य इत्यपि अनुष्ठानं तस्य तस्यैव फलाधिक्यम् इत्यादि विचारः। इदानीं यः वेदाध्ययनं कृत्वा अर्थज्ञानं सम्पाद्य यदि अनुष्ठीयते किञ्चित् कर्म अनुतिष्ठति, तर्हि तस्य किञ्चित् फले साद्गुण्यवत्। अतएव इदानीं विधिवाक्यं ज्ञात्वा लिखितपुस्तकपाठादिना यः अर्थः, सः अर्थः यादृश विद्यया श्रद्धया अपि च एवं तरं भवति। प्रवृत्तिरपि इदानीं विधिवाक्येन प्रवृत्तिं सम्पाद्य यदि अनुष्ठानं तत्र क्रियते प्रवृत्तिः, तर्हि तादृशप्रवृत्तौ किञ्चित् अतिशयः फलपर्यन्तं गन्तव्यं। दूरं न गच्छामः। तत्तु अस्ति। प्रश्नः नो चेत् अन्यः अनुतिष्ठति फलं भविष्यति इति अस्य विश्वासः अस्ति। प्रत्यक्षं प्रत्यक्षं प्रमाणं वा तत्र प्रत्यक्षं नास्ति। न भवति। एवं तावदेव। न अवयवैरपूर्ववर्तित्वं तु न प्रतीयते। सामान्यचिन्ता सर्वेणापि प्रत्यक्षतः इदम् अवगन्तुं शक्यते वा? मूलपुरुषेण तु वेदादेव ज्ञातव्यं भवति। सा एकस्य विषये चिन्ता नास्ति। अत्रापि अनुमाय प्रवर्तते इत्येव वक्तव्यम्। एवं सत्यम्। अनुमितिरेव स्यात्। इदानीं शास्त्रस्य अपेक्षा एव न स्यात्। यदि केवलं दृष्ट्वा अनुतिष्ठति सर्वेपि दृष्ट्वा नानुतिष्ठन्ति। कश्चन तु वेदात् ज्ञात्वा तावत् सार्थक्यं सिद्धम् इति। कस्यचित् बाधबुद्ध्या ततः निवृत्तिरपि स्यात्। अतः तस्य प्रवृत्तिसम्पादनार्थं शास्त्रम् अपेक्षते एव। अतः प्रातः मनःपर्ययः इति किञ्चित् प्रत्यक्षम् उक्तं। मनःपर्ययः तत्र किमपि जैनमते प्रायः उपपादितम्।
योगिप्रत्यक्षमिव इति आगतं, तादृशं प्रत्यक्षं नवीनमते अङ्गीक्रियते अत्रापि खण्डेदेवादिमते। योगिप्रत्यक्षम् अस्ति इति प्रतिभामात्रं हा अङ्गीक्रियते। वास्तविकं तन्नास्ति खलु। योगी प्रत्यक्ष तस्य प्रत्यक्षत्वं तु नाङ्गीक्रियते। इत्युक्ते कारणत्वं तत्र विषयो भवति इति वा? तत्र स्वर्गविषये यत्र चिन्ता आगता प्रायः चतुर्थाध्याये, तत्र योगिविषये किमपि उक्तमस्ति सम्यक्। योगिनां प्रत्यक्षत्वम् इति वा? हा, यागविषये प्रत्यक्षमस्ति इति नोक्तं, किन्तु फलविषये सर्वविषयकं वा? प्रत्यक्षं भवति इति। प्रतिभाविशेषः इत्येव सर्वविषयकं प्रत्यक्षं भवति इति प्रतिभाविशेषः वा? भवति। किञ्चित् विषयं न स्मरामि, सामान्यापेक्षया स्पष्टं न स्मरामि, योगिनां किन्तु प्रतिभाविशेषः योगविषये चिन्ता भवति उक्ता, तत्र इति प्रत्यक्षमस्ति इति अङ्गीकृतं। तस्य प्रत्यक्षत्वं तु नास्ति। योगिप्रत्यक्षम् इति नाङ्गीक्रियते मम खलु? शङ्का का इत्युक्ते चाक्षुषविषये इदानीम् अन्यमते वा योगिप्रत्यक्षम् अङ्गीक्रियते वा इत्युक्ते यथा चक्षुषः शब्दविषये न व्यापारः इति सामान्यतः, योगिनः इदानीं योगिनः चक्षुः शब्दं गृह्णाति वा इति प्रश्नः, नाम एकस्य प्रमाणस्य अन्यप्रमाणविषये प्रवृत्तिर्भवति वा इति शङ्का। अत एव योगिप्रत्यक्षम् इति नाङ्गीक्रियते मीमांसकैः। न अन्ये अङ्गीकुर्वन्ति इति प्रश्नो वा मीमांसकाः अङ्गीकुर्वन्ति इति प्रश्नो वा? मीमांसायामपि उक्तं योगिप्रत्यक्षे विषये तत्र वार्तिके तु वार्तिके तद् निराकृतं वार्तिके निराकरणं जातं खलु, कृतं खलु। तत्र खण्डदेवे तत्र कारणमपि प्रदर्शितं वार्तिके निराकरणे। कदाचित् हेतुः अपि कः? तेषां मतं स्यात् विषयतः शास्त्रान्तरवासनावशात् अथवा पूर्वपक्षे स्यात्। शास्त्रान्तरवासनावशात् उक्तं। वार्तिकारेस्तु अत्यन्तं प्रत्याख्यातमेव। योगिप्रत्यक्षमिति किमपि नास्ति। निकर्षस्तु न स्वीक्रियते, अतः इदम् उपवादयितुं न दूरस्थस्य शक्यते। सूक्ष्मस्य ग्रहणम् इत्यादिकं किञ्चित् चक्षुषः सामर्थ्यानुसारेण भवति। कस्यचित् पुरुषस्य भवितुमर्हति, कश्चित् दूरं पश्यति, केशमपि पश्येत्, तद्वत् योगिनां किञ्चित् वैशिष्ट्यं भवितुमर्हति। योगेन तादृशं वैशिष्ट्यम् आसादयितुं शक्यते। तत्र पुनः शास्त्रं प्रमाणमस्ति चेत् योगशास्त्रं अतएव शास्त्र अलौकिकसन्निकर्षः इति उच्यते, तत्र तादृशस्तरे अस्माभिः तादृशं नैव अङ्गीक्रियते इति। बोधनैव प्रमाणम् इति प्रतिज्ञायाः बाधः। क्वचित् स्मरणमेव स्वीक्रियते तदंशे स्मरणं। योगस्मृतिः केनचित् योगानुष्ठानविशेषेण ईदृशं प्रत्यक्षं भवति इति यदि वदति तर्हि तत्र कथं वर्णनीयम् इति। तर्हि नैयायिकेन वेदः पौरुषये इत्युच्यते, ईश्वरेण प्रोक्तः इति न कथ्यते। कर्मविषये वदामि, चोदनात् तत्र स्मृत्या कर्म अनुष्ठेयमिति तत्तु चोद्यते। प्रमाणत्वेन न अङ्गीकृतं। कश्चन योगविशेषः योगानुष्ठानविशेषः किञ्चित् कञ्चित् प्रत्यक्षविशेषं प्रति कारणम् इति योगस्मृत्या उच्यते चेत् सः तदनुष्ठानम् इदानीं प्रत्यक्षतुल्यस्मृतौ कारणं तत्र तथा विषयावभासः भवति इति अभिप्रायः वर्णनीयः। इदानीम् अन्यप्रमाणविषयेपि प्रवृत्तिर्भवति वा इति। अन्यप्रमाणविषये स्मृतिस्तु सर्वप्रमाणविषये प्रवर्तते, तर्हि अनुभवः न भवति सः। अनुभवः तस्य पूर्वसंस्कारः आवश्यकः। यागादिविषयेपि यदि पुनः ज्ञानं चेत् स्मृतिरेव। पूर्वानुभवः तस्य कृते। तत्रापि कर्मवासना एव स्यात् खलु, कर्मवासनया एव जन्मान्तरीयसंस्कारः अपि स्यात्। इति चोदनैव प्रमाणम् इति वक्तुं न शक्यते। शक्यते। इदानीं योगी प्रत्यक्षेण किं भवति, जन्मान् स्मृतिरेव भवति। पूर्वज्ञानं तु वेदादेव, अतः वेदस्य प्रमाणता न व्याहन्य। चोदनैव इत्यस्य तत्र अन्वयः। अतः इदं सूत्रं न लक्षणनिरूपणपरं, लक्षणस्याविधानं तु केन अंशेनोच्यते इति तैः प्रतिपादितम्। अत एव इदं सूत्रं न प्रत्यक्षलक्षणं निरूपयितुं प्रवृत्तं, किन्तु धर्मे प्रत्यक्षम् अनिमित्तम् इति निरूपणार्थमेव प्रवृत्तं। कुतः धर्मस्य अलौकिकत्वात् प्रत्यक्षस्य विद्यमानपदार्थविषयत्वात् प्रत्यक्षं यत्र न प्रमाणं तन्मूलकानि भवन्ति अनुमानादीनि, तेषामपि तत्र प्रवृत्तिर्न भवति। तस्मात् पूर्वसूत्रेण चोदनालक्षणार्थो धर्मः इति सूत्रेण यः धर्मः चोदनैकगम्यः इति प्रतिपादितं, सः सिद्धान्तः अत्रापि संरक्षितो भवति इति सूत्रस्य तात्पर्यम्। एतावदुक्त्वा अत्र
प्रत्यक्षसूत्रार्थविचारः इत्यस्मिन् विषये वार्तिकानुसारेण आचार्यैः सूर्यनारायणभट्टमहाभागैः यथा सर्वेषां बोधः स्यात् तथा सरलया शैल्या प्रतिपादितं तेभ्यः सन्दर्भेऽस्मिन् प्रणतिपुरस्सरं धन्यवादं समर्पयामि। इदानीं निरञ्जनभट्टमहाभागाः मानदीपिकोक्तदिशा चैतन्यस्वरूपम् इत्यस्मिन् विषये स्वशोधपत्रं प्रस्तुवन्ति। तानहं सम्प्रार्थये विषयम् उपस्थातु। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। नमः सभायै सभापतिभ्यश्च। मानदीपिकोक्तरीत्या चैतन्यस्वरूपम् इत्यस्मिन् विषये किञ्चित् वक्तुमिच्छामि। प्रत्यक्षमेकं चार्वाकाः काणादसुगतौ पुनः अनुमानञ्च तच्चात साङ्ख्या शब्दञ्च ते अपि न्यायैकदेशिनोऽप्येवम् उपमानञ्च केचन अर्थापत्या सहितानि चत्वार्याः प्रभाकराः अभाव षष्ट्यान्येतानि भाट्टवेदान्तिनस्तथा सम्भवैतिह्यमुक्तानि तानि पौराणिका जगुः इत्येवं प्रमाणानि अभाव षष्ठ नाम अभाव षष्ट्यान्येतानि भाट्टवेदान्तिनस्तथा षष्ठान्येतानि भाट्टवेदान्तिनस्तथा इत्येवं प्रमाणानि। तत्र सर्वेपि दार्शनिकाः प्रत्यक्षं प्रमाणम् इति अङ्गीकुर्वन्त्येव। प्रत्यक्षप्रमाकरणं प्रत्यक्षप्रमाणं प्रत्यक्षप्रमा च चैतन्यमेव यस्साक्षात् अपरोक्षात् ब्रह्म इति बृहदारण्यकोक्त प्रामाण्यात्। एवञ्च प्रमाकरणं प्रमाणम् इति प्रमाणसामान्यलक्षणं षण्णाम् अपि प्रमाणानां विशेषतया लक्षणं वक्तव्यं। तत्र षट्सु प्रमाणेषु प्रत्यक्षप्रमायाः करणं प्रत्यक्षप्रमाणम् इति प्रत्यक्षप्रमाणस्य लक्षणम्। अत्र प्रत्यक्षप्रमाणम् इति लक्ष्यं प्रत्यक्षप्रमायाः करणम् इति लक्षणं। तर्हि कथं प्रत्यक्षं जायते इत्युक्ते सति घटेन सह चक्षुरिन्द्रियस्य सन्निकर्षो भवति, तदा अयं घटः इत्याकारक घटस्वरूपप्रमात्मकज्ञानं भवति। इदमेव प्रत्यक्षम् इत्युच्यते। अतः प्रत्यक्षपदं प्रत्यक्षप्रमायां तत्करणार्थे च उपयुज्यते। न्यायशास्त्रे प्रत्यक्षज्ञानं षट्प्रकारतया विभक्तमस्ति। चक्षुश्रोत्रादि पञ्चज्ञानेन्द्रियैः जायमानं चाक्षुष श्रावणादि पञ्चविधं प्रत्यक्षं, तथा मनोरूप इन्द्रियेण जायमानं सुखादि प्रत्यक्षम् इत्येवं। तर्हि वेदान्ते किं नाम प्रत्यक्षत्वम् इति चेत् इन्द्रियजन्यज्ञानत्वं प्रत्यक्षप्रमात्वम् इति यदि उच्यते तदानीं सुखादीनां प्रत्यक्षत्वं न स्यात्। वेदान्ते मनसः इन्द्रियत्व अनङ्गीकारात् तथापि सुखादीनां प्रत्यक्षेण अनुभवः जायते, तदानीमपि इन्द्रियजन्यज्ञानत्वम् इति लक्षणस्वीकारे सुखदुःखादिप्रमायाम् अव्याप्तिः। यतः अस्मिन् मते सुखादीनां ज्ञानानां प्रत्यक्षत्वेपि इन्द्रियजन्यत्वं नास्ति। अतः वेदान्ते प्रत्यक्षप्रमा चैतन्यमेव। वृत्तिप्रतिबिम्बितं चैतन्यं वृत्त्यभिव्यक्तचैतन्यं वा प्रमा, न तु शुद्धं चैतन्यं। तस्य अज्ञान अनिवर्तकत्वेन प्रमात्व अयोगात्। तथा च ज्ञानं चैतन्यं ब्रह्म आत्मा संवित् इत्यादीनां समानार्थकत्वं। प्रमा इत्यनेनापि ज्ञानप्रकारः ज्ञायते इत्यतः प्रत्यक्षप्रमा चैतन्यम् इति युक्तं वक्तुम्। एवञ्च श्रुतावपि ब्रह्म इति विशेषस्य साक्षात्वम् अपरोक्षत्वम् इति विशेषणं दत्तम्। इन्द्रियादिना अथवा क्वचित् साधनान्तरेण वा ब्रह्मणः अथवा शुद्धचैतन्यस्य प्रत्यक्षत्वं नास्ति। इदं वक्तुमेव श्रुतौ साक्षात् इति पदं दत्तम्। अपरोक्षप्रमाणेन ब्रह्मणः साक्षात्कारत्वं न भवति इत्यतः अपरोक्षत्वम् इति उक्तम्। एवञ्च वेदान्तसिद्धान्ते चैतन्यमेव प्रत्यक्षप्रमा। तदानीं प्रश्नः एवमुदेति, ब्रह्मणः वा चैतन्यस्य वा उत्पत्तिः कुत्रापि श्रुतौ न श्रूयते। तद्विपरीततया तस्य अनादित्वं तथा आत्मन आकाशसम्भूतः इत्यादि वाक्यैः तेनैव सृष्टिः श्रूयते। प्रमा च घटो ज्ञातः, इदानीं घटो ज्ञातः इत्यादि रूपेण उत्पद्यते इति अस्माकम् अनुभवः। एवञ्च श्रुत्यनुभवयोर्विरोधः
इति चेत् सत्यं साक्षात् ब्रह्मात्मभूतं चैतन्यम् अनादि, अत्र न कोऽपि सन्देहः। तथापि अन्तःकरणवृत्तिः तस्य नित्यचैतन्यस्य अभिव्यक्तिं करोति। अन्तःकरणवृत्तौ नित्यस्य चैतन्यस्य प्रतिबिम्बो भवति, तदेव चिदाभासः इत्युच्यते। अन्तःकरणवृत्तिः इन्द्रियार्थसन्निकर्षादिना प्रतिक्षणम् उत्पद्यमानमेव भवति, इदं च स्वभावजन्यम्। अतः अस्य जन्यवर्तिविशिष्टचैतन्यस्य आदिमत्वम् अस्त्येव। इत्युक्ते चैतन्यमपि स्वोपादानभूतवृत्त्या सह उत्पद्यते इति। अतः इदं च स्वभावजन्यं नाम अन्तःकरणवृत्तिप्रतिक्षणम् उत्पद्यते, उत्पद्यमानमेव भवति इति। उत्पद्यमाना वृत्तिः वृत्तिः उत्पद्यमाना एव भवति। इदं च स्वभावतः नाम कस्य स्वभावः? प्रतिबिम्बितचैतन्यस्य स्वभावः। अन्तःकरणवृत्तौ प्रतिबिम्बितचैतन्यस्य स्वभावः इति। तदपेक्षया वृत्तेः स्वभावः, वृत्तेः स्वभावः अथवा अन्तःकरणस्य स्वभावः सा वृत्तिं करोत्येव। अन्तःकरणस्य स्वभावः इति वक्तव्यम्। अन्तःकरणस्य वृत्त्यात्मकं ज्ञानं खलु, अतः वृत्ति नाम ज्ञानविशेषः, ज्ञानविशेषः। तत्र इत्युक्ते अथवा वेदान्तपरिभाषायां वृत्तिप्रतिबिम्बितं चैतन्यं ज्ञानं। यथा वृत्तिरित्युच्यते इति वृत्तेः स्वरूप, वृत्तिः नाम वृत्त्यात्मकं ज्ञानं। यथा वृत्तिः इति वेदान्तपरिभाषायां यथा कुल्यात्मना केदारान् प्रविश्य तद्देव तदाकारं भजते, सैव वृत्तिरित्युच्यते इति तादृशस्वरूपं यत् ज्ञानं जायते तदेव ज्ञानं वृत्तिः इति, वृत्त्यात्मकं ज्ञानम् इति कथ्यते। अन्तःकरणस्य स्वभावः इति वक्तव्यम्। यथा ज्ञानस्य स्वभावः इति वक्तुं न शक्यते। अतः अस्य जन्यवृत्तिविशिष्टचैतन्यस्य आदिमत्वम् अस्त्येव। इत्युक्ते चैतन्यमपि स्वोपादानभूतवृत्त्या सह उत्पद्यते इति। अतः इन्द्रियेषु तस्यैव जन्यचैतन्यस्य करणत्वम् अपि प्रतीयते, तदेव प्रमाणशब्देन कथ्यते। शुद्धं स्वप्रकाशं तस्य सिद्धौ प्रमाणव्यापारस्य अपेक्षा नास्ति, परन्तु तद्भिन्नपदार्थानां प्रकाशने अन्तःकरणवृत्तिरूपप्रमाणस्य अपेक्षा भवति। चैतन्यस्य अनादित्वेपि वृत्तिविशिष्टत्वेन आदिमत्वं युज्यते। एवञ्च सत्यं ज्ञानम् इत्यादिना शुद्धे एव मुख्यं ज्ञानत्वं सिद्ध्यति। वृत्तिः अन्तःकरणस्य धर्मः इति कृत्वा न तस्य प्रमातृप्रमाणत्वं, परन्तु प्रतिबिम्बितवृत्तौ ज्ञानावच्छेदकत्वात् ज्ञानत्वोपचारः। एवञ्च चैतन्यं त्रिविधं: प्रमाणचैतन्यं, प्रमातृचैतन्यं, विषयचैतन्यं चेति। तत्र घटादिविषयावच्छिन्नं चैतन्यं विषयचैतन्यं, अन्तःकरणवृत्त्यवच्छिन्नं चैतन्यं प्रमाणचैतन्यं, अन्तःकरणावच्छिन्नं चैतन्यं प्रमातृचैतन्यम्। उपाधिना चैतन्यं भेदं प्राप्नोति चेदपि वस्तुतः एकमेव तत्। इदञ्च उक्तं मानदीपिकायाम्। अक्षरं कूटस्थं चिन्मात्रमविशेषितम् इत्यनेन नेति नेति इत्यपोहेन इतरनिषेधे सति चिन्मात्रं ब्रह्माद्वितीयम् अवशेषितं भवति इति। एवञ्च उपाधिकृतभेदे सत्यपि साक्षात् शुद्धम् एव चैतन्यं स्वप्रतिबिम्बविभ्रमः इति। भागवतोक्तदिशा अज्ञानकृतैः उपाधिभिः इन्द्रियैः तत्प्रतिफलितैः स्वचिदंशैः च विषयीक्रियते इति। वस्तुतः बिम्बप्रतिबिम्बयोः ऐक्येपि अज्ञानेन प्रमातृ प्रमाण प्रमेय इति व्यवहारो युज्यते। मणिर्यथा उपादानेन नानावर्णे जलेऽपि च तन्मयो भवते तद्वदात्मापि मनसा कृतः इति। यथा स्फटिकमणिः उपादीनां जपाकुसुमादीनां भेदेन भिन्नवर्णतया स्थितो भवति, तथा एकमेव चैतन्यम् अन्तःकरणादि उपाधिना तत्तद् विषयाकारज्ञानम् इति कथ्यते। एवम् उपाधिकृतभेदेन प्रमातृप्रमाणादिभेदः दृश्यते चेदपि तस्य स्वरूपे शुद्धे वा चैतन्ये न कोऽपि भेदः वर्तते, एकमेव तत् इति शम्। यदि प्रश्नाः सन्ति प्रष्टुमर्हति। प्रत्यक्षप्रमाणविषये तु ऐक्यं सम्पादनीयम्, एकमेव तत्
परमार्थचैतन्यस्य विषयः प्रमाणचैतन्यस्य च ऐक्यं कथं यदा तस्य प्रत्यक्षत्वं एतादृशचैतन्यत्रयं यदि एकं भवति तदानीमेव ज्ञानं प्रत्यक्षम् इति व्यवहारः भवति। षट्सु दर्शनेषु प्रत्यक्षस्य समानं लक्षणमस्ति वा उत किमपि वैशिष्ट्यमस्ति वा? न श्रुतं। षट्सु दर्शनेषु प्रत्यक्षस्य समानं लक्षणमस्ति वा उत किमपि वैशिष्ट्यमस्ति वा? वैशिष्ट्यमस्ति। सर्वत्रापि वा? प्रत्यक्षस्य खलु इन्द्रियार्थसन्निकर्षः इन्द्रियार्थसन्निकर्ष एव प्रत्यक्षमिति जन्यं ज्ञानं प्रत्यक्षमिति किन्तु इति नैयायिकाः एवं स्वीकुर्वन्ति किन्तु वेदान्तिनां मते तु इन्द्रियार्थसन्निकर्ष इत्येव यदि उच्यते तदानीं नालं भवति। यतोहि सुखादीनां प्रत्यक्षत्वम् अस्ति खलु सुखादीनां प्रत्यक्षत्वं मनसा गृह्यते मनः न इन्द्रियम् इत्यादिकं। मनः इन्द्रियम् इत्यत्र अभिप्रायभेदः अस्ति वेदान्तिनां मते। मनःषष्ठानि इन्द्रियाणि इति भगवद्गीतावचनं प्रमाणमिति स्वीकुर्वन्ति। मनसः इन्द्रियत्वम् इति एकः पक्षः मनसः इन्द्रियत्वं नास्ति इति एकः पक्षः तत्र पक्षद्वयमस्ति वेदान्तिनां मतेपि अस्ति इति अङ्गीक्रियते तर्हि ऐक्यं न बाध्यते। तदापि शाब्दापरोक्षं स्वीकुर्वन्ति तदपि भवतु किन्तु इन्द्रियद्वारा इति भवति तत् प्रत्यक्षं तेषां इन्द्रियं कार्यं न करोति मनसः भवति खलु मनसः इन्द्रियत्वम् अङ्गीकृत्य अतएव तस्मिन् पक्षे लक्षणम् अन्यत् भवति। इदानीम् इमानि इन्द्रियाणि इन्द्रियं तु अवश्यम् अङ्गीकर्तव्यम् यथा आचार्यरुक्तं यतोहि शमः कः नाम अन्तरिन्द्रियनिग्रहः शमः इति उच्यते अस्माभिः। इन्द्रियलक्षणं बाह्येन्द्रियान्तरिन्द्रिय साधारणं किञ्चित् अन्यत् कर्तव्यं किमपि न लब्धं चेत् तर्हि एतद् अन्यतमत्वम् इत्येव कर्तव्यं भवेत्। ज्ञानक्रिया अन्यत्र साधनत्वम् इति कर्तव्यम्। तत्र समन्वयः कथञ्चित् भवितुम् अर्हति यतः शमः नाम मनसः संस्कारः मनः किं रूपम् इति विषयः अन्यः यद्यपि अन्तरिन्द्रियसंस्कारः इति अस्ति किन्तु मनसः अन्तरिन्द्रियसंस्कारः इत्यस्य तात्पर्यं कुत्र मनसः संस्कारः मनः किं रूपम् इत्यत्र तु विचारः अन्यः। अतः शमः इति तस्य विवरणार्थम् इन्द्रियत्वम् अपेक्षितमेव इति नास्ति कथञ्चित् अस्ति तद् वाक्यमस्ति अन्तरिन्द्रियनिग्रहः इन्द्रिय इति पदम् अस्ति तस्मात् इन्द्रियत्वम् अङ्गीकर्तव्यमिति तत्तु इन्द्रियत्व अङ्गीकर्तॄणां मते तत् युज्यते ये नाङ्गीकुर्वन्ति तत्रापि मतद्वयमस्ति खलु वेदान्तिनां मतेपि इन्द्रियत्वं क्वचित् नाङ्गीकुर्वन्ति किन्तु मनःषष्ठानि इन्द्रियाणि इत्यत्र तत् महान् विचारः परिभाषाकारैः इन्द्रियत्वम् अङ्गीकृतम्। तदा अयमे विषयः अस्ति तदापि उक्तं नैयायिकानां यदभिप्रेतं शब्देतरोद्भूतगुणम् इति लक्षणरीत्या इन्द्रियत्वं शब्देतरोद्भूतविशेषगुण अनाश्रयत्वे सति ज्ञानकारणमनस्संयोग इत्यदिन्द्रियत्वं तद् मनसः न अभिप्रेतम् इन्द्रियत्वं तु अभिप्रेतं तदेव सत्यं सत्यम् अस्त्येव अन्यत्रापि प्रमाणं लभ्यते नास्ति इति किन्तु पक्षद्वयम् अस्ति। दीपिकोक्तदिशा चैतन्यस्वरूपम् इति विषये स्वशोधपत्रं प्रस्तुतवते श्री निरञ्जनभट्टाय धन्यवादः। इदानीं तत्राध्यक्षान् आचार्यान् सुब्राजभट्टमहाभागान् सम्प्रार्थये प्रत्यक्षस्य वर्तमानग्राहित्वम् इति स्वविषय उपस्थितिपूर्वकम् अध्यक्ष भाषणञ्च कृत्वा अस्मान् उद्बोधयन्तु इति। श्री गुरुभ्यो नमः। विशुद्ध ज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्ति निमित्ताय नमः सोमार्धधारिणे। अयि मान्याः सर्वे च गुरुस्थानीयाः एवं सर्वाश्च सर्वे च छात्राः विशेषतः
अत्र अस्माकम् आह्वानम् अङ्गीकृत्य गुर्जरप्रदेशात् समागताः मध्यप्रदेशात् समागताः श्रीमन्तः सन्दीपशर्मा महोदयाः अस्मिन् दर्शनेषु प्रत्यक्षप्रमाणविमर्शः इत्यस्मिन् सत्रे इदानीं विचारः विमृष्टः। विशिष्य मीमांसासत्रम् इति न, मीमांसायाः वेदान्तस्य च विचारः इदानीं विमृष्टः। यद्यपि मीमांसायामपि प्रत्यक्षम् इदानीं कैश्चित् पृष्टं प्रत्यक्षम् इति सर्वत्र दर्शनेषु समानं वा इति, किन्तु प्रत्यक्षलक्षणं सामान्यतः सर्वत्र समानमेव, क्वचित् लक्षणे शब्दे भेदः स्यात्। यतः इन्द्रियार्थसन्निकर्षजन्यं ज्ञानं प्रत्यक्षम् इत्यत्र कस्यापि विरोधो वा आपत्तिर्वा नास्ति। क्वचित् यत्र इन्द्रियत्वं मनसः इन्द्रियत्वं नाङ्गीक्रियते तेषां मते कश्चन क्लेशः स्यात्, यथा वेदान्तिनाम् एकदेशिनां मते। तथापि सामान्यतः इन्द्रियार्थसन्निकर्षजन्यं ज्ञानं प्रत्यक्षम् इति। इदानीं मीमांसाशास्त्रे यद्यपि धर्मे प्रत्यक्षस्य प्रामाण्यं नाङ्गीक्रियते, धर्माधर्मविवेचनार्थं प्रवृत्तम् इदं मीमांसाशास्त्रम्। अतः शास्त्रप्रमेयभूते धर्मे प्रत्यक्षस्य अवसरः नास्ति। तर्हि प्रत्यक्षसूत्रं किमर्थम् अवतरितं? प्रत्यक्षसूत्रावतारे संगतिः का इति जिज्ञासायाम् अथातो धर्मजिज्ञासा इत्यनेन सूत्रेण धर्मजिज्ञासां प्रतिज्ञाय भगवान् जैमिनिः द्वितीयेन सूत्रेण चोदनालक्षणोऽर्थो धर्मः इत्यनेन वेदबोधितश्रेयस्साधनताकः धर्मः इति धर्मस्य लक्षणं प्रमाणञ्च एकेनैव सूत्रेण सूचितं। तत्र चोदनैव प्रमाणं, चोदना प्रमाणमेव इति तस्य प्रमाणत्वमपि अङ्गीकृतं धर्मे। एवं धर्मस्य लक्षणमपि चोदनालक्षणः अर्थः इति वेदबोधितश्रेयस्साधनताकः धर्मः, वेदबोधितश्रेयस्साधनताकत्वं धर्मत्वम् इति पर्यवसानं कृतं। तदनन्तरं तस्य निमित्तपरिष्टिः इत्यनेन सूत्रेण तस्य पूर्वसूत्रेण प्रतिपादितस्य धर्मस्य अथवा चोदना लक्षणलक्षितस्य धर्मस्य निमित्तस्य, निमित्तं नाम प्रमाणं विवक्षितं, निमित्तस्य प्रमाणस्य परिष्टिः परीक्षा कर्तव्या इति तृतीयसूत्रे विचारः प्राप्तः। परीक्षा इत्यस्य विमर्शः इत्यर्थः। तत्रापि विशिष्य प्रमाणपुरस्सरं युक्त्यादिभिः विमर्शः इति परीक्षा शब्दस्य पारिभाषिकः अर्थः। ततः इदानीं जिज्ञासा जाता, धर्मे वेद एव प्रमाणम् उत प्रत्यक्षादिकमपि इति। यतः लोकसिद्धत्वात् प्रत्यक्षादेः प्रत्यक्षादिकमपि प्रमाणं भवितुम् अर्हति वा इति जिज्ञासायां सूत्रकारैः सूत्रितं सत्संप्रयोगे पुरुषस्येन्द्रियाणां बुद्धिजन्म तत्प्रत्यक्षं विद्यमानोपलम्भनत्वात् इति अनुपूर्वी सूत्रम्। तत्र सत्संप्रयोगे पुरुषस्येन्द्रियाणां बुद्धिजन्म तत्प्रत्यक्षम् इत्येतावत्पर्यन्तं प्रत्यक्षलक्षणम् अनिमित्तं विद्यमानोपलम्भनत्वात्, अनिमित्तम् इदम् अप्रमाणम्, इदं प्रमाणं न भवति। कुतः? विद्यमानोपलम्भनत्वात्। प्रत्यक्षस्य विद्यमानवस्तुनः ग्राहकत्वेन धर्मस्य च अतीन्द्रियत्वेन इदं प्रत्यक्षं धर्मे प्रमाणं भवितुं नार्हति इति सूत्रार्थः वर्णितः। इदम् एकदेशभूतं प्रत्यक्षप्रमाणम् इत्यपि कश्चन पक्षः,
तस्य धर्मे प्रत्यक्षं प्रमाणं न भवति इत्येतत् सूचनार्थम् इति एकः पक्षः इति पक्षद्वयम् अस्ति। यतोहि इदानीं श्रीमद्भिः सूर्यनारायणभट्टवर्यैः उक्तं प्रत्यक्षप्रमाणबोधनार्थम् इदं सूत्रं न प्रवृत्तम् इति। यद्यपि सत्यं, किन्तु तत्र इयं संगतिरस्ति। यदि प्रत्यक्षलक्षणं न उरीक्रियते अथवा तस्य स्वरूपं न प्रदर्श्यते तर्हि इदं प्रत्यक्षं अत्र न प्रवर्तते इति वक्तुं न शक्यते। अतः प्रथमतः तत् स्वरूपं नाम लक्षणं किञ्चित् प्रदर्शनीयम् इति आक्षेपः प्राप्तः। तदा इदं लोकसिद्धं यत् प्रत्यक्षमस्ति तत्तु न प्रवर्तते इति कथितम्। अतः यदि इदं लक्षणं नास्ति इति पक्षः अङ्गीक्रियते तर्हि लोकसिद्धस्य प्रत्यक्षस्य अनुवादकम् इदम् अयं सूत्रभागः लोकसिद्धप्रत्यक्षप्रमाणस्य अनुवादकः। यदि इदं प्रत्यक्षस्य प्रमाणबोधकम् इति अङ्गीक्रियते, इदम् एतादृशलक्षणलक्षितं प्रत्यक्षं धर्मे न प्रवर्तते इति यदि अङ्गीक्रियते तर्हि प्रमाणबोधकं प्रत्यक्षस्य लक्षणबोधकं। यदि लक्षणं न अङ्गीक्रियते, लक्षणस्य प्रमाणलक्षणस्य विचारः मीमांसकानां न उद्दिष्टः न विवक्षितः इति अङ्गीक्रियते तर्हि लोकसिद्धप्रत्यक्षप्रमाणस्य लक्षणस्य अनुवादकम् इदं तावदेव। तत्र सूत्रस्य यथाश्रुतः अयमर्थः सत्संप्रयोगे पुरुषस्येन्द्रियाणां बुद्धिजन्म तत् प्रत्यक्षम् इति। सत्संप्रयोगे सता विद्यमानेन अर्थेन सह इन्द्रियाणां संप्रयोगे सन्निकर्षे सति पुरुषस्य या बुद्धिः यत् ज्ञानं जायते तत् प्रत्यक्षम् इति सामान्यतः लोकसिद्धप्रत्यक्षस्य स्वरूपबोधकम् अथवा नैयायिकादिभिः सर्वैः सामान्यतः यत् प्रत्यक्षं प्रमाणं ये अङ्गीकुर्वन्ति चार्वाकप्रभृतिभिः प्रत्यक्षम् एकमेव प्रमाणम् इत्यपि आरम्भः खलु। एवञ्च सर्वेषामपि इदं लक्षणं समानम् अथवा इदं स्वरूपं समानम्। एवञ्च इदं प्रत्यक्षं धर्मे न प्रवर्तते इति तु सामान्यतः सर्वसम्मतमेव। कुतः विद्यमानवस्तुनः ग्राहकत्वात् प्रत्यक्षस्य धर्मस्य अतीन्द्रियत्वेन इदं लौकिकं प्रमाणं प्रत्यक्षं न प्रवर्तते इति। तत्र सत्यम् अतीन्द्रियत्व इत्युक्तौ तस्य भविष्यत्कालिकत्वात् अदृष्टरूपत्वात् इत्यर्थः। अतीन्द्रियत्वे किं बीजम् इत्युक्तौ अदृष्टरूपत्वम्। अतः लौकिक इन्द्रियग्राह्यत्वं नास्ति, लौकिकप्रमाणग्राह्यत्वं नास्ति। अतः तन्मूलकत्वात् अतीन्द्रियत्वम्। इदानीं इदानीं तदेव इदानीम् अयं विचारः आगतः। इदानीं यागः धर्मः इति कथ्यते। यागस्य यागत्वेन धर्मत्वं न अङ्गीक्रियते, किन्तु श्रेयस्साधनत्वेन यागस्य धर्मत्वं, श्रेयस्साधनत्वं तु न प्रत्यक्षसिद्धं। तदेव भट्टपादैः श्रेयस्साधनता ह्येषां नित्यं वेदात् प्रतीयते ताद्रूप्येण च धर्मत्वं तस्मान्नेन्द्रियगोचरः इति। श्रेयस्साधनत्वेन रूपेण तस्य धर्मत्वं यागादेः, श्रेयस्साधनत्वं तु वेदमात्रगम्यम्। सत्यम् अस्ति अस्ति नित्यकर्मणामपि वस्तुतः तत्र मतभेदः अस्ति, अनुपत्तिर्भवति। यतः भाट्टमते मोक्षार्थी न प्रवर्तेत तत्र काम्यनिषिद्धयोः नित्यनैमित्तिके कुर्यात् प्रत्यवाय जिहासया इति धर्मेण पापमपनुदति इत्यादि श्रुतिभिश्च यद्रात्र्या पापमकारुषं यदह्ना पापमकारुषम् इत्यादि मंत्रेभ्यः मंत्रलिंगादपि विशिष्य धर्मेण पापमपनुदति इत्यस्य श्रुतिवाक्यस्य नित्यनैमित्तिकरूप धर्मस्य पापनाशकत्वम् इति। यथा नित्यनैमित्तिकयोः पापक्षये एव फलम्,
काम्यकर्मणां तु तत्तद् अधिकारविधि बोधितं चित्रे आजेत पशुकामः ज्योतिष्ठोमेन स्वर्गकामो जेत इत्यादि अधिकारविधि बोधितं तत्तत् फलं किन्तु नित्यनैमित्तिकयोः पापक्षये एव फलम् इति मीमांसकसिद्धान्तः तत्र धर्मस्य लक्षणं किमुच्यते चोदनालक्षणो अर्थो धर्मः इदानीं तादृश स्वर्गादिफलविशिष्टस्य यागस्य धर्मत्वम् इति वदामः स्वर्गादिफलविशिष्टत्वेन यागस्य धर्मत्वं फलबोधकत्वेन सत्यं स्वर्गादिफलविशिष्टत्वेन यागस्य धर्मत्वम् इत्युक्तौ किं चोदना चोदनालक्षणो अर्थो धर्मः वेदबोधितश्रेयसाधनताकः तत्र तेन रूपेण अस्य धर्मत्वम् इत्यस्य कोऽर्थः धर्मः यागस्य तु प्रत्यक्षमपि भवितुमर्हति परन्तु तावता यागप्रत्यक्षः इति वक्तुं शक्यते धर्मप्रत्यक्षः इति वक्तुं न शक्यते तदस्य यागस्य रूपद्वयं यागत्वेन रूपेण प्रत्यक्षत्वम् अङ्गीक्रियते लोकसिद्धः विशिष्टधर्मस्य प्रत्यक्षं न जातं धर्मत्वं न प्रत्यक्षम् अपूर्वविशिष्टते इत्युक्तौ श्रेयस्साधनत्वस्य स्वर्गादिसाधनत्वविशिष्ट यागस्य तदेव तस्य धर्मत्वं नास्ति इत्यस्य कोऽर्थः धर्मस्य लक्षणं प्रत्यक्षेण न गृहीतं कस्य धर्मत्वं नास्ति धर्मत्वम् इति लक्षणम् उच्यते कस्य धर्मत्वं नास्ति इति वेदबोधितेष्टसाधनता तद् वेदबोधितत्वांशः प्रत्यक्षेण गृह्यते इति एतेषाम् आशयः प्रायः यागस्य स्वर्गविशिष्टत्वेन रूपेण धर्मत्वम् इति वदामः स्वर्गविशिष्टत्वेन रूपेण इति न नैव नैव स्वर्गसाधनत्वेन रूपेण तत्र धर्मत्वं नाम किं धर्मत्वं श्रेयस्साधनत्वं श्रेयसाधनत्वम् इति अलौकिकोपायेन श्रेयसाधनत्वम् अयम् अंशः श्रेयस्साधनत्वम् इत्युक्तमेव अलौकिकसाधनत्वम् अर्थात् सिद्धं खलु श्रेयसाधनत्वं भोजनेपि अस्ति तस्य तु धर्मत्वं नास्ति यस्य तु अलौकिकद्वारेण अपूर्वादिद्वारेण श्रेयसाधनत्वम् अत एव वेदबोधितत्वम् इति पृथक् न कृतम् अत एव वेदबोधितश्रेयस्साधनताकत्वम् इत्युक्तं तत्तु लक्ष्यम् धर्मत्वम् इति धर्मः किं रूपः स्वीकृतः तत्र किमर्थम् इत्युक्ते इदानीं मनसः क्वचित् मनस्त्वेन कारणत्वम् इन्द्रियत्वेन कारणत्वम् इति वदामः लोके शास्त्रव्यवहारः अस्ति तद्वत् तत्र अवच्छेद्यावच्छेदकभावः विवक्षितः अस्ति सत्यं कारणतावच्छेदकधर्मः भिद्यते तद्वत् अत्र किमपि अस्ति अस्ति अत्र श्रेयस्साधनत्वेन रूपेण प्रत्यक्षं तु न जायते एतत् किमपि अवच्छेदकं विवक्षितं भवति यतः कस्य अवच्छेदकं श्रेयस्साधनत्वं धर्मः यागादिः विशेष्यत्वेन भासते तत्र प्रकारः भवति धर्मः श्रेयस्साधनत्वं धर्मत्वेन रूपेण धर्मस्य ज्ञानं वेदेनैव भवितुम् श्रेयस्साधनत्वेन श्रेयसाधनत्वम् इति आगतं श्रेयसाधनत्वेन श्रेयसाधनस्य ज्ञानं धर्मः नाम श्रेयसाधनं तस्य श्रेयसाधनम् इत्युक्ते किञ्चित् अपूर्वद्वारेण इति उक्तम् तदेव अपूर्वद्वारेण यत् श्रेयसाधनत्वं तद्विशिष्टस्य यागादेः प्रत्यक्षं भवितुं नार्हति अतः तेन रूपेण तस्य धर्मत्वं तत्रैव इदानीं नित्यनैमित्तिककाम्यकर्मसु इदानीम् अन्वयः भवति श्रेयसाधनत्वेन यागस्य धर्मत्वम् इति वदामः सत्यं वाक्यं पृच्छ्यते तत्र तृतीयान्तप्रयोगः क्रियते तत्र किमपि अवच्छेद्यावच्छेदकभावादिकं विवक्षितमस्ति वा इति श्रेयसाधनत्वेन यागस्य धर्मत्वम् इति यदा उक्तं यथा तत्र उच्यते मनसः इन्द्रियत्वेन कारणत्वं क्वचित् मनस्त्वेन कारणत्वम् इति तद्वत् अत्र किमपि तत्र वक्तव्यं यतः यागस्य यागत्वेन रूपेण न धर्मत्वं यागस्य अतः श्रेयसाधनत्वेन धर्मत्वम् अभेदः अस्ति प्रयोज्यप्रयोजकभावः कथं वक्तुं शक्यते इति तत्र किं विवक्षितं तत्र श्रेयसाधनत्वरूपधर्मः इदानीं विवक्षितः कस्यचित् अवच्छेदकत्वेन विवक्षितो वा किं कुत्र तत् धर्मत्वम् इत्युक्ते धर्मपदव्यवहार्यत्वं तावदेव तथा किञ्चित् तावदेव इत्थम्भूतलक्षणे इत्युक्ते किं भवति धर्मत्वम् इत्युक्ते धर्मत्वप्रकारकज्ञानविषयत्वं तावदेव तथा व्याख्यानं कर्तव्यमेव इति
अतः धर्मत्वरूपधर्मः श्रेयस्साधनत्वरूपः रूपेण तस्य अवच्छेदकत्वं वक्तव्यं कथञ्चित्। धर्मपदवाच्यत्वे इदं प्रयोजकं प्रयोज्यत्वे तृतीया इति स्वीकृतम्। अन्यथा यागादेः धर्मत्वं वक्तुं न शक्यते प्रत्यक्षसिद्धत्वात्। सामान्यतः लोकसिद्धत्वेन यागो नाम देवतोद्देश्यं द्रव्यत्यागः, स च क्रियारूपः प्रत्यक्षः, अतः तस्य अतीन्द्रियत्वं नास्ति, प्रत्यक्षत्वमेव स्यात्। अत एव श्रेयस्साधनत्वेन रूपेण यागादेर्धर्मत्वम्। एवञ्च सूत्रे प्रत्यक्षलक्षणम् उक्तम् अथवा तस्य स्वरूप अनुवादकमपि वा भवेत्। सत्संप्रयोगे पुरुषस्येन्द्रियाणां बुद्धिजन्म तत् प्रत्यक्षम् इति। अत्र सामान्यतः शुक्तिरजतादिज्ञानेषु एतत् अतिव्याप्तं स्यात् इति। यतोहि तत्रापि इन्द्रियसन्निकर्षः अस्ति, किन्तु यत् ज्ञानं जायते तत् प्रत्यक्षं प्रमाणं न भवति। अतः किमुक्त वृत्तिकारैः तत्र यत्सत्पदयोः व्यत्ययं कृत्वा तस्य सूत्रार्थः विवृतः। यथा सत्संप्रयोगे पुरुषस्येन्द्रियाणां बुद्धिजन्म तत् प्रत्यक्षम् इत्यदुक्तं, तत्र तैः सूत्रविवरणम् एवं कृतं, तत्संप्रयोगे पुरुषस्येन्द्रियाणां बुद्धिजन्म सत् प्रत्यक्षम् इति। यत् सत् पदयोः इदानीं यत्संप्रयोगे पुरुषस्य यत्संप्रयोगे शुक्तिसंप्रयोगे शुक्तिशकलसंप्रयोगे सन्निकर्षे यत्संप्रयोगे पुरुषस्येन्द्रियाणां बुद्धिजन्म सत् सत्संप्रयोगे इति सूत्रे अस्ति खलु। तत्संप्रयोगे इदानीं यत्तत्पदयोः व्यत्यासः। सत्संप्रयोगे पुरुषस्येन्द्रियाणां बुद्धिजन्म तत् इति अग्रे अस्ति। इदानीं यत्पदम् अत्र आनीय तत्पदम् अत्र आनीय आरम्भे विद्यमानं यत् सत्पदं तत्र अन्वयः कृतः वृत्तिकारैः। इदानीं सूत्रस्वरूपम् एवं भवति, यत्संप्रयोगे पुरुषस्य अस्ति तत्संप्रयोगे पुरुषस्येन्द्रियाणां बुद्धिजन्म सत् प्रत्यक्षम् इति। इदानीं यत्संप्रयोगे तत्संप्रयोगे नाम शुक्तिशकलसंप्रयोगे सति तत्संप्रयोगे पुरुषस्य इन्द्रियाणां बुद्धिजन्म सत् प्रत्यक्षं। यत् सत् यत् तत्स्वरूपं भवति, यथार्थं भवति, तदानीमेव तत् प्रमाणं भवति। यदि शुक्तिशकलं यदि ज्ञायते, शुक्तिशकलं दृष्ट्वा, तर्हि तत् स च सत्संप्रयोगः भवति। यदि शुक्तिशकलं दृष्ट्वा अथवा शुक्तिशकलेन इन्द्रियसन्निकर्षः भवति, तर्हि इदं रजतमिति ज्ञानं यदि जायते, तर्हि सत्संप्रयोगः न भवति। सत्संप्रयोगः न भवति, तेन सह संप्रयोगः न भवति। अतः विषयः ग्राह्यः। अतः ज्ञानस्य लक्षणं तद्वारा तत् साधनस्यापि लक्षणं। ज्ञानविषय सन्निकृष्टेन्द्रियजन्य ज्ञानं प्रत्यक्षम्। इदानीं क्वचित् लक्षणे तत्र प्रमेयनिरूपणद्वारा प्रमाणनिरूपणं भवति। तत्साधनं विषयः गृह्यते, शुक्तिशकलं गृह्यते इति विषयः गृह्यते। तदानीं ज्ञप्तौ इदानीम् अन्वयः वक्तव्यः, न भवति। अतः यथाश्रुतः अर्थः एवं अन्वयद्वारा वक्तव्यः इति वृत्तिकारैः तस्य सूत्रार्थविचारः परामृष्टः। एवञ्च इदं प्रत्यक्षसूत्रम् अथवा प्रत्यक्षसूत्रे विमृष्टं यत् प्रत्यक्षलक्षणम् अथवा तत् स्वरूपं धर्मे न प्रवर्तते इति सूत्रार्थः विवृतः। तत्र तदेव पुनः धर्मे प्रत्यक्षं न प्रमाणम् इति वदामः। धर्मे न प्रमाणम् इति सप्तम्यर्थः कः, कुत्र अन्वयः? धर्मविषये न प्रमाणं, धर्मविषयकप्रमाजनकं न भवति इति। किञ्चित् एकस्मिन् मते तत्र मतद्वयमपि एकीकृत्य विचार्यते चेत् क्लेशः। इदानीं भाष्यमते कथं सूत्रार्थः इत्युक्ते
सत्संप्रयोगे पुरुषस्य न इन्द्रियाणि सूत्रार्थे मम नास्ति तत्र सप्तम्यर्थक धर्मे धर्म विषयसप्तमी एव वक्तव्या भवति धर्मविषये प्रत्यक्षं न प्रमाणम् इति अस्ति खलु तदानीं वाक्ये सप्तम्यर्थः कः वैषयिकसप्तमी धर्मविषयकप्रमाजनकत्वं न प्रत्यक्षं प्रमाणं धर्मविषयकप्रमाजनकं न यतः इदानीं सप्तम्यर्थत्रये अन्यतमः वक्तव्यः वैषयिकसप्तमी वक्तुं न विना सति सप्तमी वा अथवा प्रमायाः अनधिगतत्व घटितत्वात् अनधिगत अबाधितार्थबोधकत्वम् अनधिगतत्वमपि अपेक्षितं तत्र अंशद् प्रमात्वं नाम अनधिगत अबाधितार्थबोधकत्वं प्रमाणत्वं घटितत्वादिति न इदं प्रमाणं तद् ग्रहणयोग्यमेव नास्ति यतः वर्तमानग्राहि धर्मस्तु उक्तरीत्या अवर्तमानः तदानीं किं भवति इदानीम् अनुमानं तर्हि धर्मे प्रमाणं भवति वा प्रत्यक्षाभावात् अनुमानं सूत्रां न प्रवृत्ति उपायः नास्ति खलु अतः अनुमानमपि न भवति प्रत्यक्षमूलकत्वात् इदानीम् अनुमानमपि धर्मे प्रमाणं न इति वक्तव्यं तदानीं किं भवति धर्मविषयक प्रमाजनकं न अनुमानम् इति वक्तव्यं परन्तु अनुमानप्रयोगेण किञ्चित् साधनं श्रुतिद्वारा वा क्रियते खलु श्रुतिरेव खलु तत्र प्रमाणं श्रुतिः प्रमाणमस्ति यथा इदानीं किं मङ्गलं समाप्तिफलकम् आचार्येण श्रुतिः अनुमीयते अस्ति खलु अस्ति तेन प्रकारेण किं भवति धर्मविषयक प्रमाजनकत्वम् अनुमानस्य आयाति व्याप्तिः नास्ति इत्यतः अनुमानं प्रमाणं न भवति इति उच्यते तैः उक्तरीत्या अर्थापत्तिगम्यः धर्मः इति वक्तुं शक्यते अर्थापत्तिस्थाने अनुमानं प्रयुज्यते तत्र चिन्ता नास्ति अत्र किं भवति अनुमितश्रुतिगोचरः धर्मः इत्येव स्वीक्रियते न तु साक्षात् धर्मः एव तदेव धर्मसामान्यम् इदानीं श्रुतौ खलु तात्पर्यं भवति शक्यते श्रुतौ खलु समन्वयः भवति एव स्वीकर्तव्यम् मङ्गलमाचरति तावता किञ्चित् फलकम् इति तावद्वा वयं अपूर्वसाध्यकम् अनुमानं बहु भवितुम् अर्हति साध्यते तदेव अनुमानम् इत्यनेन अनुमानमपि श्रुतिद्वारा धर्मः नैव भासते इति वक्तुं न शक्यते किन्तु श्रुतिद्वारा एव खलु तदेव वदामि श्रुतिद्वारा अस्ति अतः तद्व्यावर्तनाय किमपि विशेषणं दातव्यं भवति तत्र वार्तिके अथातो धर्मजिज्ञासा इत्यत्र विशेषजिज्ञासा एव तत्र उक्ता इत्यतः सामान्यम् अर्थापत्य वस्तुतः इदानीम् अनुमानम् इति यद् उच्यते तत् अर्थापत्तिरूपम् अस्ति भवतु तर्हि तत्र अर्थापत्या तावत् धर्मसामान्यमेव गृह्यते सः धर्मः कः इति तु न गृह्यते तत्र तु चोदना एव प्रमाणं तत्र एवं लक्षणं तर्हि विशेष एव चोदनया यदि गृह्यते तर्हि सामान्यमपि गृहीतं भवति फलविशेषोऽपि आचारेण खलु तत्र वेदबोधितश्रेयस्साधनताकः धर्मः श्रोत्रियाः यं फलम् उद्दिश्य किन्तु तत्र एवं वक्तव्यं फलकत्वेनैव श्रुति वेदबोधितश्रेयस्साधनताकः धर्मः इति तु लक्षणं खलु तत्र वेदबोधितत्वं किञ्चित् परिष्कर्तव्यं भवति वेदबोधितत्वञ्च वेदेतरप्रमाणेन स्वातन्त्र्येण अबोध्यत्वे सति वेदबोध्यत्वम् इत्यंशः योजनीयः तदानीं किं भवति अनुमानादिषु स्वातन्त्र्येण बोध्यत्वं नास्ति द्वारा तदानीं वेदबोध्यत्वम् इति यद् सूत्रकारैः उक्तं नाम वेदबोधितश्रेयसाधनताकः इत्यस्य सर्वत्र समन्वयः भवति एवञ्च इदं प्रत्यक्षं धर्मे प्रमाणं न भवति इति सिद्धं चोदनैव प्रमाणम् इति सूत्रकारैः चोदनासूत्रे यत् चोदनाप्रमाणकत्वं धर्मस्य उक्तं तस्य समर्थनं क्रियते यद्यपि षट्प्रमाणानि अङ्गीकुर्वन्ति भट्टाः सूत्रकारैः प्रत्यक्षं मात्रं प्रमाणम् उक्तम् इति प्रमाणम् अस्ति इति पक्षे चेदपि भाष्यकारैः अवशिष्टानां पञ्चानां प्रमाणानां लक्षणानि उक्तानि अतः षण्णामपि प्रमाणानां प्रमाणत्वं तस्य विचारः अग्रे क्रियते
इदानीं प्रत्यक्षसूत्रार्थविचारः इति इदानीं श्रीमद्भिः आचार्यैः सूर्यनारायणभट्टमहोदयैः प्रत्यक्षसूत्रार्थविचारः सम्यक् विमृष्टः। कथं प्रत्यक्षसूत्रार्थः अथवा सूत्रस्य प्रवृत्तिः भवति इत्यादि विषये महान् विचारः अस्ति। तद्विषये विमर्शः कृतः। एवं श्रीमद्भिः निरञ्जनभट्टमहोदयैः मानदीपिकायां चैतन्यस्वरूपम् इत्यस्मिन् विषये विचारः उपस्थापितः। तैः तत् यथा चैतन्यस्वरूपम् इत्यत्र अपरोक्षप्रत्यक्षत्वं वेदान्तिभिः अङ्गीक्रियते, तस्यापि कथं मनसः इन्द्रियत्वम् अङ्गीकृत्य तद्वारा तत्रापि प्रत्यक्षत्वम् अस्ति न वा इति विचारः मानदीपिका ग्रन्थोक्तदिशा विचारः कृतः। सम्यक् द्वाभ्यामपि विद्वद्भ्यां विमर्शः कृतः। अतः इदं सत्रं सुष्ठु सम्पन्नम् इति अहं भावयामि। एवञ्च अग्रे पुनः श्वः इदं सत्रम् अनुवर्तते। प्रत्यक्षप्रमाणविमर्शः इति यद्यपि प्रत्यक्षं प्रमाणम् इति सर्वेषु दर्शनेषु स्वस्वविचाराः स्वस्वदर्शनानुसारेण स्वस्वविचाराः विमृष्टाः। तत्तद् अनुसारेण तत्तत् शास्त्रानुसारेण विद्वद्भिः अग्रेपि इदानीं पूर्वमपि विमर्शः जातः, अग्रेपि विमर्शः अनुवर्तते। अतः सर्वेभ्यः मम व्यक्तिगतधन्यवादान् समर्प्य अहं विरमामि। अत्र आचारस्थलेपि अनुमानस्य साध्यं श्रुतिपूर्वकत्वमेव भवति खलु। नाम श्रेयसाधनत्वं तु अनुमानेन साधयितुं न शक्यते। सत्यं, श्रुतिपूर्वकत्वमेव अङ्गीकर्तव्यं। अनुमानस्य साध्यं श्रुतिपूर्वकत्वं। यतः अनुमानस्य साध्यं यदि श्रेयसाधनत्वं स्यात् तर्हि अनुमानेन धर्मत्वं गम्यते। वेदबोधितेष्टसाधनताकत्वमेव साधयति। नाम शिष्टत्रैवर्णिकपरिग्रहस्य मीमांसायां या परिपाटी अस्ति तत्र तु इयं स्मृतिः अथवा अयम् आचारः स्मृतिमूलकः इति स्मृतिमूलकत्वमात्रं तत्र अनुमीयते। श्रेयसाधनत्वं तु नानुमीयते। अत एव शिष्टत्रैवर्णिकपरिग्रहस्य साक्षात् श्रेयसाधनत्वेन सह व्याप्तिरस्ति वा इति नैयायिकमते वा। वेदबोधितकर्तव्यताकं मङ्गलं वेदबोधितश्रेयस्साधनं पुनः अनुमानान्तरं स्यात्। कर्तव्यताकं कर्तव्यताकत्वं हेतुः कृत्य पुनः अनुमानान्तरं वक्तव्यं स्यात्। मङ्गलं सफलं वेदबोधितश्रेयस्साधनताकत्वं नास्ति। मङ्गलं सफलम् अविगीतशिष्टाचारविषयत्वात् इति। अविगीतत्वमपि योजनीयं स्यात्। तत्तु योजनीयं, तत्तु सामान्यतः अवश्यम् अपेक्षितमेव, अविगीतशिष्टाचारविषयत्वात् इति। अतः अविगीतशिष्टाचारविषयत्वात् तर्हि व्यतिक्रमसाहसादिकम् इति यत् अविगीतत्वं नाम धर्मशास्त्र अविरुद्धत्वम् इत्यर्थः। न अत एव पृच्छामि, व्यतिक्रमसाहसप्रदर्शनादिकम् इति यत् भाट्टदीपिकायाम् उक्तं तादृशस्यापि शिष्टत्रैवर्णिकपरिगृहीतत्वम् अस्ति। केनचित् अनुष्ठितत्वं चेदपि अन्ये शिष्टाः त्रैवर्णिकाः तद् धर्मत्वेन न परिगृह्णन्ति। शिष्टत्रैवर्णिकपरिगृहीतत्वं नाम इदानीं तत्र भोजनविषये कश्चन नियमं स्वयं करोति, नाम कश्चन एकः, तत्र परिग्रहः इति व्यवहारो नास्ति वा? नाम अहम् एकस्मिन् दिने एकवारमेव भोजनं करिष्यामि इति कश्चन, तर्हि परिग्रहस्य व्याप्तिरस्ति इति तत्र आचारस्य प्रामाण्यं कदा भवति? सः शास्त्र अविरुद्धः भवति चेदेव धर्मद्वयेनापि व्याप्तिरस्ति, वेदबोधितकर्तव्यताकत्वेनापि व्याप्तिरस्ति, फलत्वेनापि व्याप्तिरस्ति। तर्हि व्यार्तिके न सामान्यविशेषाभ्याम् इत्यारभ्य किञ्चित् उक्तं, व्याप्तिरेव नास्ति इति केन अभिप्रायेण उक्तम् इति? विशिष्टस्य कथमिदं ज्ञानं जातम् इति पृष्टे
तदग्रे मूलान्वेषणं तु कर्तव्यमेव भवति। तत्र मङ्गलं सफलम् इत्यत्र कथम् अस्ति? मङ्गलं सफलम् अविगीतशिष्टाचारविषयत्वात् इति अनुमानेन किं क्रियते? सफलत्वं साध्यते। सफल इदानीं मम कृते अनुमानं प्रमाणं भवति। यः आचरति यः शिष्टः आचरितवान् तस्यापि कृते अनुमानमेव प्रमाणम् इति वक्तुं न शक्यते। श्रुतिः प्रमाणम् इति वदामः, सर्वेषां कृते श्रुतिः प्रमाणम्। अतः प्रमाणविचारः सर्वसाधारणेन कर्तव्यः। सर्वसाधारणप्रमाणं धर्मे किं स्यात्? श्रुतिरेव भवितुमर्हति। तत्र हेतुः कः? न तावता अनुमानं न प्रमाणमिति न वक्तुं शक्यते। एकस्य अस्ति चेदपि न प्रमाणमिति व्यवहारः साधु वा? अयमेव भावः, सर्वसाधारणप्रमाणं नास्ति इति। व्यक्तिविशेषस्य मूलप्रमाणं नास्ति। तर्हि वार्तिकं कथं योजनीयं? तावदेव मूलप्रमाणं नास्ति इति वक्तव्यम्। अन्यथा सर्वसाधारण्यं न स्यात्। नैयायिकाः अङ्गीकुर्वन्ति, अन्ये नाङ्गीकुर्युः इति। किन्तु प्रमाणम् इत्युक्तौ सर्वसाधारणं भवेत्। धर्मः इत्युक्तौ तर्हि वार्तिके न सामान्यविशेषाभ्यां धर्मसम्बन्धदर्शनं लिङ्गस्य कस्यचित् सिद्धम् इति उक्तं। व्याप्तिरेव नास्ति इति। साक्षात् अनुमानं प्रमाणं न भवति इति उक्तं। प्रत्यक्षमूलकत्वात् अग्रे गत्वा तत्र अर्थापत्तिः प्रमाणं भवितुम् अर्हति इति विचारः कृतः। अर्थापत्तेरपि स्वातन्त्र्येण धर्मबोधकत्वं नास्ति, किन्तु इत्युक्ते केवलं धर्मसामान्यं बोधयितुं शक्नोति। अयं सुखी अस्ति, अस्तु, कश्चन धर्मः कृतः, तस्मात् सुखकारणं किञ्चित् अस्ति, काचित् क्रिया अनुष्ठिता, तस्मात् एवं रूपेण या काचित् क्रिया यस्य कस्यचित् फलस्य साधनं जगद्वैचित्र्यदर्शनात् अर्थापत्या इदं ज्ञायते इति तद्वक्तुं शक्यते। तावता धर्मे प्रवृत्तिस्तु भवितुं नार्हति। प्रवृत्त्यनुकूलं यद् धर्मं तत्तु वेदेनैव भवितुमर्हति। अस्य कर्मणः इदं फलम् इत्यत्र अर्थापत्तिः प्रमाणं भवितुं नार्हति। धर्मसामान्ये अनुमानमपि कस्यचित् प्रमाणं स्यादिति वा? तावत् व्यभिचारः तत्र कुतः? यदि प्रमाणं तर्हि प्रवृत्तौ सहकारी स्यात्। अस्य फलस्य किं साधनमिति न ज्ञायते, किञ्चित् अस्ति इति ज्ञायते। अनेन यथा उक्तम् आचार एव फलमपि बोधयति। एतत् फलोद्देशेन अयम् आचारः अत्र प्रसिद्धः इति। अनुमानेन इति तत्स्थले अनुमानं यथा भवति तदानीं साध्यमेव एवम्। इदानीं परन्तु धर्मे अन्यत् प्रमाणं श्रुतिं विहाय अन्यत् प्रमाणं न भवति इत्यपि मीमांसायां सूत्रे एव उक्तम्। अभिप्रायः मूलप्रमाणं तदेव, स्वातन्त्र्येण प्रमाणं न भवति इति। तर्हि सफलत्वेन व्याप्तिः श्रुतिद्वारा इति खलु वक्तव्यं। श्रुतिरेव तदेव उच्यमानं। सफलत्वेन आचारात् सफलत्वं यद् तैव आचारस्यापि आचारेण स्मृतिं ज्ञात्वा आचारस्थले अनुमानं यदा उक्तं तदानीं सफलत्वम् इति यत् साध्यं तत्र फलं योजयित्वैव साध्यं वदामः इति। विघ्नध्वंसफलकं मङ्गलकरणं प्रवृत्तिसाधकत्वमपि स्यात् शिष्टत्रैवर्णिकपरिग्रहात् इत्यनुमानं चेत् श्रेयसाधनत्वमेव साध्यं भविष्यति। अतः इदमपि प्रमाणं स्यात् तद्वारणाय। अग्निहोत्रं कर्म व्याप्तिरेव फलकम् इत्यत्र किं प्रमाणम्? तत्तु श्रुतम्। इदानीं तदेव श्रुतिमूलकत्वेन कलु आचारस्य प्रामाण्यं वक्तव्यम्। अतएव पृच्छामि शिष्टत्रैवर्णिकपरिग्रहः। इदानीम् अनुमानस्यापि प्रामाण्यम् इत्युक्ते अर्थापत्तेरपि प्रामाण्यमस्ति, किन्तु श्रुतिद्वारा एव वक्तव्यं। स्वातन्त्र्येण नास्ति इति तदेव श्रुतिपूर्वकत्वम् अनुमीयते चेत् क्लेशः नास्ति। यत्र श्रेयसाधनत्वं सफलत्वम् अनुमीयते तदानीं प्रश्नः। तत्र स्मृतेः खलु सफलत्वं साध्यते। अनुमाने वा अर्थापत्तौ न अनुमाने वा अर्थापत्तौ वा? अर्थापत्तौ चेत् कल्प्यम् अग्निहोत्रहोमः स्वर्गसाधनकः इत्यंशः अनुमानेन यत् साध्यते सः अंशः कथम् आगतः? श्रुत्या एव खलु। श्रुतिगम्यः खलु। तदेव उच्यते। मङ्गले चित्रायागं करोति, तं दृष्ट्वा अन्यः करोति, तस्मात् ज्ञातवान् सः। नास्ति तत्र तु तथा प्रवृत्तिः न भवति। तद् उक्तं खलु मूलपुरुषेण तथा प्रवृत्तिः नाङ्गीकृता। किन्तु तेन प्रवृत्तिस्य फलं भवति, फलं न भवति खलु। फलं न भवति।
अधीतवेदस्य एव खलु फलं तत्रैव फलसाधनत्वम् नियमकोटौ तदपूर्वमस्ति अस्तु तत्र प्रवृत्ति अतिशयः जायते इति वक्तव्यं तत्र तादृशप्रवृत्तेः फलसाधनत्वमपि नास्ति नास्ति तदेव अन्यथा अनधिकारिणा कृतस्यापि फलजनकत्वं स्यात् अध्ययनविधेः वैर्थ्यापत्तिः एव अनुमीयते या श्रुतिः प्रत्यक्षश्रुतिः यत्र नास्ति तादृशे कर्मणि मिथ्या ज्ञात्वा एव प्रवृत्तिः इत्युक्ते अनुमानेन श्रुतिं ज्ञात्वा प्रवर्तते चेदेव फलम् इति तथैव वक्तव्यं भवति प्रत्यक्षश्रुतिः क्वचित् नास्ति इति स्थलमस्ति वा प्रत्यक्षश्रुतिः अस्माकं मूलश्रुतिः अस्त्येव तादृशस्थले किं कर्तव्यं श्रुतिः अनुमीयते मूलभूतश्रुतिं ज्ञात्वा एव खलु न तत्रापि ज्ञायते। तावत्पर्यन्तं तु अनुष्ठानमेव। मूलभूतश्रुतिसत्ता अनुमीयते नैव तत्र यथा स्मृतिः अस्ति तावत्पर्यन्तं तस्य मूलभूतश्रुतिज्ञानं न भवति तावत्पर्यन्तं तु तस्य अनुष्ठानमेव नास्ति खलु। तथा नास्ति खलु स्मृतीनां विषये एवं तथा तत्र यदि स्मृतिः अस्ति स्मृतिः श्रुतिमूलिका इति तु अयं सिद्धान्तः खलु सर्वत्र स्मृतिषु श्रुतिमूलकत्वं सिद्धान्तितं तस्याः यदि तादृशमूलभूता श्रुतिः नोपलभ्यते तर्हि इदानीम् उच्छिन्ना श्रुतिमूलं स्यात् तस्याः स्मृतेः मूलम् इदानीं नष्टं स्यात् अथवा शाखान्तरीयवचनं स्यात् अथवा सर्वत्रापि स्मृतिमूलं विधिरूपेणैव वर्तते इति नास्ति नियमः कदाचित् अर्थवादरूपेण कदाचित् मन्त्ररूपेण कदाचित् अत्यन्तं सूक्ष्मरूपेण श्रुतिः स्यात् वयं ज्ञातुं न शक्नुमः चेदपि ऋषिभिः तन्मूलं अतः तादृशस्थले विधिः उन्नीयते स्वाध्यायजेतव्यः इत्यत्र स्वाध्यायपदेन स्मृतिरपि वा तर्हि ग्राह्यं स्वाध्यायशब्देन स्वशाखीयः वेद एव खलु अष्टकानुष्ठानेन एतस्य फलं कथं जायते अष्टकानुष्ठाने अध्ययनं तदेव नास्ति न तत्र मूलभूतश्रुत्यनुमानं कृत्वा एव अध्ययनसाध्यं यदनुष्ठानं तत्र अध्ययनेनैव अनुष्ठानं कुर्यात् तावानेव नियमः कर्तुं शक्यते तर्हि प्रकृतस्थले कुत्र अष्टकादिस्थले न अनुमानं यत्र प्रवर्तते इति आरब्धं प्रकृतं मङ्गलाचरणादौ तत् लौकिकं खलु न अनुमानेन श्रेयसाधनं फलविशेषसाधनत्वम् अनुमितं प्रयोजकं भवति वा सफलत्वेन तदेव मम स एव मम प्रश्नः आसीत् श्रुतिरपि साध्यशरीरे योजनीया योजनीयं तर्हि श्रुतिपूर्वकत्वमेव साध्यते यदि आचारस्य यदि कारणत्वम् अङ्गीक्रियते श्रुतिमूलकत्वम् अर्थसिद्धमेव तदानीं यतः आचारः न तद् ज्ञातुं न शक्यते इति महोदय तथा व्याप्तिर्नास्ति सफलत्वेन आचारविषयत्वस्य सफलत्वेन व्याप्तिरेव नास्ति दर्शादिवत् इत्युक्तौ श्रुतिमूलकत्वम् आगतं प्रत्यक्षाभावात् दर्शादे दृष्टान्तः सफलत्वे अप्रयोजकम् इदानीं दर्शादेः सफलत्वमपि श्रुतिबोधितत्वादेव खलु अन्यथा दर्शः सफलः इत्यत्र किं प्रमाणम् ज्ञानं विना इदं प्रयोजकमिति ज्ञातुं न शक्यते श्रुतिबोधितकर्तव्यताकर्तव्यज्ञानं विना सफलत्वस्य शिष्टाचारविषयत्वं प्रयोजकमिति अनुमानं तत्तु सिद्धान्त अयं तु अवश्यं श्रुतिबोधितकर्तव्यता तत्तु अनुमितमेव एवं किं निर्णीतं तावत्पर्यन्तं श्रुतिबोधितकर्तव्यताकत्वं न ज्ञायते तावत्पर्यन्तं सफलत्वं निश्चेतुं न शक्यते तर्हि श्रुतिपूर्वकत्वम् अनुमाय तेन हेतुना पुनः अनुमान्यं साधयितुं शक्यते तावता हेतुकोटौ श्रुतिः प्रविष्टा इत्यतः
शिष्टाचारविषयत्वेनापि सफलत्वम् अनुमातुं शक्यते हा। परन्तु श्रुतिबोधितकर्तव्यताकत्वं ज्ञातुं तर्हि हेतुकोटौ श्रुतिप्रवेशो जातः इत्येव समाधानः। साध्यको न न श्रुतिपूर्वकत्वं ज्ञात्वा यदि शिष्टाचारेण अनुमानं हा एवं। एवं च तर्हि स्मार्तकर्मणि अध्ययनापूर्वस्य कर्मणि किं भवति तत्र यथा मन्त्रलिङ्गादिद्वारा इदं तु न स्वीकृतं खलु काचित् शाखा आसीत् सा उच्छिन्ना तथा तु अत्र न स्वीकृतं परन्तु अत्र न स्वीकृतं भट्टदिग्गादौ न स्वीकृतम् अर्थवादमूलिका श्रुतिः भवितुमर्हति मन्त्रमूलिका श्रुतिः याञ्जना प्रतिनन्दन्ति मन्त्रः उपलभ्यते तस्य अष्टकायां कर्मणि विनियोगः स्मृतिबलात् स्मृतिः तर्हि मन्त्रकल्पितश्रुतिमूलिका इयं स्मृतिः भवति तर्हि तन्मन्त्राध्ययनेन तदनुष्ठानं कर्तव्यम् शिष्टाचार इदानीं मङ्गले तु तथापि नास्ति यत्र शिष्टाचार एव प्रमाणमस्ति अन्यत् प्रमाणमेव नास्ति तादृशस्थले शिष्टाचारादेव ज्ञात्वा तदर्थं नियमविधिः इति नास्ति खलु शिष्टाचारादेव ज्ञात्वा अनुष्ठातुं शक्यते अन्यः उपायः एव तस्य मूलमस्ति इति मत्वा वा अथवा शिष्टाचारेण अन्यत् क्रियते इत्यतः शिष्टाचारः अस्ति चेत् मूलमस्ति इत्येव अर्थः किन्तु न ज्ञायते चेदपि एतावत् कालपर्यन्तं एकवारं बन्धौ अनुमतिः भवति चेत् पुनः पुनः सर्वा प्रक्रिया दीर्घा न भवति पर्वते वह्निः एकवारम् अनुमितः पुनः द्वितीयपर्वते वह्निः अनुमातव्यश्चेत् बहु क्लेशः न कथ्यते अतः अस्माभिः नैव ज्ञायते श्रुतिः अनुमिता वा नानुमिता वा इति किमपि न ज्ञायते शिष्टाचारपृष्ठो वयम् अनुतिष्ठामः इति भवान् वदति परन्तु सर्वा प्रक्रिया भवति बहु शीघ्रं भवति किन्तु तत्रापि मूलं तु सिद्धमेव श्रुतिमूलकत्वम् इति आचार्याः सुब्राय वी भट्टमहाभागाः सत्रस्यास्य आध्यक्षं वहन्तः प्रत्यक्षस्य वर्तमानग्राहित्वम् एवं प्रत्यक्षसूत्रविचारः इत्यादि विषयान् अस्माकं कृते बोधितवन्तः। इमे च आचार्याः परिसरस्य मीमांसा विद्याशाखायाः मूलस्तम्भरूपाः मीमांसा धर्मशास्त्रादि शास्त्रेषु कृतभूरिपरिश्रमाः। तेभ्यः अहं प्रणतिपुरस्सरं हार्दं धन्यवादं समर्पयामि। विद्वद्गोष्ठ्याः समन्वयकान् आचार्यान् नवीनहोळ्ळ महाभागान् सम्प्रार्थये तेभ्यः फलादिदानेन तान् सभाजयन्तु इति। एवमेव सत्रस्यास्य अध्यक्षान् आचार्यान् सुब्रायभट्टमहाभागान् सम्प्रार्थये आचार्येभ्यः सूर्यनारायणभट्टवर्येभ्यः फलादिदानेन तान् सभाजयन्तु इति। एवं निरञ्जनभट्टमहाभागाः दीपिकोक्तदिशा चैतन्यस्वरूपम् इति विषये स्वशोधपत्रं प्रस्तुतवन्तः। तेभ्यः अपि फलादिदानेन तान् सभाजयन्तु इति सम्प्रार्थये। एवम् उपस्थितेभ्यः सर्वेभ्यः विद्वद्भ्यः एकेन वाक्येन धन्यवादं समर्पयामि। उपस्थितेभ्यः ये छात्राः तेभ्यः अपि धन्यवादं समर्प्य शान्तिमन्त्रेण इदं सत्रं समाप्यते। श्वः साक्षात् 10 वादने सत्रस्य आरम्भः।